श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र युष्माकं पुरतः। अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णवर्णममलं समिद्धं विश्वतोमुखम्। एतस्य श्लोकस्य पदविच्छेदं पश्यामः। अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं उत अशनं हुताशनं सुवर्णवर्णम् अमलं समिद्धं विश्वतोमुखम्। एतस्य अन्वयः एवं भवेत्। जातवेदं हुताशनं सुवर्णवर्णम् अमलं समिद्धं विश्वतोमुखं प्रज्वलितम् अग्निं वन्दे। एतस्य संस्कृतभाषया भावार्थः एवं विद्यते। अत्र अग्नेः प्रार्थना अस्ति, अग्निम् अहं वन्दे। सः अग्निः कीदृशः अस्ति? सः जातवेदः अस्ति। जातं वेत्ति इति जातवेदः। नाम यः कोऽपि जन्म प्राप्नोति अस्मिन् जगति तस्य विषये एषः जानाति। जातवेदम्। अग्नेः अन्यत् नाम वर्तते। हुताशनं, हुतं यत् वयं होमकर्मणि दद्मः, अर्पयामः, तत् सः अश्नाति, हुतम् अश्नाति, तादृशः हुताशनः तं। सुवर्णवर्णं, सुवर्णस्य वर्णः यथा भवति तथा भवति एतस्य वर्णः। कनकस्य वर्णः भवति तथा। अमलं, सः मलरहितः अत्यन्तशुद्धः भवति, तादृशम् अग्निं वन्दे। पुनश्च समिद्धं, यत्किमपि वयं समित्रूपेण दद्मः तत् स्वीकरोति। पुनश्च विश्वतोमुखं, विश्वस्य मुखरूपेण वर्तते। एषः अग्निः देवतानां पत्रवाहकः इव कार्यं करोति। वयं यत्किमपि अग्नौ दद्मः सः देवेभ्यः वितरति। अतः जगतः मुखरूपेण एषः वर्तते। मुखे एव वयम् आहारं स्थापयामः। अतः विश्वतोमुखः, तं विश्वतोमुखम् अहं वन्दे। प्रज्वलितं, कीदृशः सः? सः सदापि जाज्वल्यमानः भवति, प्रज्वलितः भवति, तादृशः वर्तते अग्निदेवः। तं प्रज्वलितम् अग्निदेवम् अहं वन्दे इति अत्र सामान्यः अर्थः। अयं श्लोकः अनुष्टुप् छन्दसि विद्यते। एकवारं प्रयत्नं कुर्मः गातुम्। अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णवर्णममलं समिद्धं विश्वतोमुखम्। एतस्य श्लोकस्य पठनाभ्यासं कुर्वन्तु। अग्रिमं श्लोकं स्वीकृत्य पुनः आगच्छामि। धन्यवादः।